वेल्कम टू ईपीजी पाठशाला। ईपीजी पाठशालायाः कृते सर्वेभ्यः हार्दं स्वागतं व्याहरामः। मम नाम जे रामकृष्णः इति तिरुपतिस्थ राष्ट्रीय संस्कृत विद्यापीठस्य व्याकरणविभागे आचार्योऽस्मि। सम्प्रति लघुशब्देन्दुशेखरस्य दशमं पत्रं समाश्रित्य स्त्रियाम् इति सूत्रार्थविचारः प्रचलिष्यति। अस्य पाठस्य मुख्याः अंशाः सन्ति यथा प्रस्तावना, उपोद्घातः, लिङ्गम् अर्थनिष्ठं केवलान्वयि इति निरूपणं, तत्र नागेशाशये निरूपणं, कौण्डभट्ट आशयस्य निरूपणं, तत्र नागेशोपाध्यायस्य सिद्धान्तः पाठस्य सारः इत्येते अंशाः मुख्यतया निरूप्यन्ते। अतीते पाठे स्त्रियाम् इति सूत्रस्य लघुव्याख्यानं कृतं। तत्र स्तनकेशवती स्त्रीशा लोमशः पुरुषस्मृतः इत्यादि लौकिकलिङ्गलक्षणं, तस्य लौकिकलिङ्गस्य आश्रयणे भृकुंसादिषु अतिव्याप्तिः तथा खट्वावृक्षादिषु अव्याप्तिश्च प्रदर्शित। तद्वारणाय मृगतृष्णा दृष्टान्तः, गन्धर्वनगरदृष्टान्तः, आदित्यगजदृष्टान्तः, वस्त्रान्धरिदृष्टान्तः इत्यामरीत्या चत्वारः दृष्टान्ताः समाश्रिताः। कथञ्चिदपि लौकिकलिङ्गस्य समाश्रयणे दोषः आयाति। कुतः इत्युक्ते तटस्त्रिषु तटशब्दार्थविषये एवं दारादिशब्दविषये च लौकिकलिङ्गस्य समाश्रयणे दोषः आयाति इति हेतोः संस्थानप्रसवो लिङ्गम् इति वैयाकरणानां स्वीयं लिङ्गलक्षणं समाश्रितं। तथा सत्त्वादीनाम् उपचयादिनापि लिङ्गव्यवस्था कृता। एवं शिष्टप्रयोगानुसारेण च तत्तच्छब्दानां लिङ्गव्यवस्था इत्याद्याः अंशाः अतीते पाठे विचारिताः सन्ति। शेखररीत्या स्त्रियाम् इति सूत्रस्य व्याख्यानं सम्प्रति क्रियते। अष्टाध्याय्यां चतुर्थाध्यायस्य प्रथमे पादे तृतीयमिदं सूत्रम् अत्र ज्ञाप्रातिपदिकात् इति अधिक्रियते। एवञ्च इदम् अधिकारसूत्रं स्त्रियाम् इति स्वस्थले वाक्यार्थबोध अजनने स्वानन्तरवर्तिषु सूत्रेषु उपकारकत्वम् अधिकारत्वम् इति अजाद्यतष्टाप् इत्यादिभिः विधीयमानाः वक्ष्यमाणाः टाबादयः प्रत्ययाः स्त्रियां भवन्ति इत्यस्य अर्थः। स्तनकेशवती स्त्री स्यात् इत्यादि स्त्रीत्वलक्षणं नाश्रीयते। संस्थानप्रसोलिङ्गमास्थेयं सुकृतान्ततः सत्त्वादीनाम् अपचये स्त्रीत्वं सति संभवे लौकिकं लिङ्गोऽप्याश्रीयते इत्याद्याः अंशाः अत्र प्रस्तोष्यन्ते। अत्र लघुशब्देन्दुशेखरकाराः एवं वदन्ति। अचेतनखट्वा वृक्षादिसाधारणं लिङ्गं तु सत्त्वादीनां गुणानाम् उपचय अपचयस्थितिरूपं क्रमेण पुंस्त्रीनपुंसकाख्यम् एकार्थे शब्दान्यत्वात् दृष्टं लिङ्गान्यत्वम् इति भाष्योक्तेः अर्थनिष्ठं केवलान्वयी। इयं व्यक्तिः, इदं वस्तु, अयं पदार्थः इति व्यवहारस्य पदार्थमात्रे सत्त्वात्। शेखरकाराणां नागेशोपाध्यायानां पङ्क्तयः सम्प्रति एतासां पङ्क्तीनाम् अर्थः विवरिष्यते। स्लैड् 7। अत्र प्रश्नः, खट्वादयः स्त्रीलिङ्गाः लोके प्रयुज्यन्ते, इदं न युज्यते। कुतः? अत्र स्त्रियां टाप् विधीयते अजाद्यतष्टाप् इति सूत्रेण। स्त्रीत्वं नाम लौकिकं लिङ्गम् आश्रियते चेत् स्तनकेशवती स्त्री स्यात् इति लक्षणं समाश्रितं। यथा अजा गौरी इत्येवम् आदिषु इदं लौकिकं लिङ्गलक्षणं घटते। किन्तु अचेतनाः ये खट्वादयः सन्ति तत्र तु इदं लौकिकं लिङ्गलक्षणं न घटते इति हेतोः कथमत्र स्त्रीत्वं। यदा स्त्रीत्वं लौकिक स्त्रीत्वं नास्ति
तर्हि अजातदष्टापित्यादिना सूत्रेण टावित्यादीनां प्रवृत्तिर्न स्यात् इति प्रश्नः कृतः। तत्र समाधानमुक्तं सत्त्वादीनाम् उपचयादिना लिङ्गव्यवस्था इति। सत्त्वं नाम सत्त्वाख्यः गुणः आदि येषां ते सत्त्वादयः तेषां सत्त्वादीनाम्। अत्र आदिशब्देन रजोगुणस्य तमोगुणस्य च ग्रहणं। तथा च त्रयाणाम् येषां वृद्धिः पुंस्त्वं यत्र सत्त्वरजस्तमोगुणानां त्रयाणामपि वृद्धिर्भवति तत्र पुंस्त्वम्। यत्र एतेषां त्रयाणां सत्त्वरजस्तमोगुणानाम् अपचयः न्यूनता भवति तत्र स्त्रीत्वम्। यत्र एतेषां त्रयाणां गुणानां साम्यं नाम समानता भवति तत्र नपुंसकम् इति व्यवस्था तत्र कृता। अत्र भाष्यकारैः उक्तं तस्मान्न अवैयाकरणैः शक्यं लौकिकं लिङ्गम् आस्थातुम् अवश्यञ्च अत्र स्वकृतान्तः आस्थेयः कोसो सुकृतान्तः संस्थानप्रसवो लिङ्गम्। अतीते पाठे इदं प्रस्तुतं। स्त्रियाम् इत्युच्यते किं स्त्रीत्वं नाम इति प्रश्नः कृतः। तदानीं लौकिकं लिङ्गलक्षणम् आश्रीयते इति। यदि लौकिकं लक्षणम् आश्रीयते चेत् पूर्वम् उक्तमेव भृगुंसादिषु दोषः आयाति, खट्वावृक्षयोश्च लिङ्गव्यवस्था न सिद्ध्यति। तस्मात् न वैयाकरणैः शक्यं लौकिकं लिङ्गम् आस्थातुं। वैयाकरणाः लौकिकं लिङ्गम् आश्रयितुमत्र न प्रभवन्ति। अवश्यञ्च स्वकृतान्तः तत्र आस्तेयः, स्वीयः सिद्धान्तः कश्चन आश्रयणीयः। अतः वैयाकरणमतरीत्या लिङ्गमेकं लिङ्गलक्षणं वक्तव्यं। कोसो स्वकृतान्तः नाम अयं सिद्धान्तः कः, वैयाकरणसिद्धान्तः कः इत्युक्ते संस्थानप्रसवो लिङ्गम् इति लक्षणम् उक्तं। संस्थानं नाम तिरोभावः, प्रसवः नाम प्रवृत्तिः आविर्भावः। एतदुभयं यत्र नास्ति साम्यावस्था नाम स्थितिः। अत एव सामान्येन पुंसकम् इत्युद्घोषः वर्तते। यथा मृदु पचति इत्यादिषु, स्तोकं पचति इत्यादिषु। उपचय अपचय सत्त्वेपि साम्यावस्था रूपस्थितिः नपुंसकम् इत्युच्यते। उपचयः तत्र नास्ति वा अस्ति, अपचयः नास्ति वा अस्ति, किन्तु यत्र साम्यं वर्तते तदानीं नपुंसकम् इति व्यवस्था कृता। अत्र भर्तृहरिः आविर्भावस्थिरोभावः स्थितिश्चेत्यनुपायिनः धर्मामूर्तिषु सर्वासु लिङ्गत्वेनानुदर्शिताः इति। आविर्भावः इत्युक्ते उपचयः यत्र भवति तत्र पुंस्त्वम्। केषाम् उपचयः? पूर्वमुक्तया रीत्या सत्त्वादीनां त्रयाणां गुणानाम् उपचयः यत्र तत्र पुंस्त्वम्। तिरोभावः उपचयः स्त्रीत्वं। पुनः सत्त्वादीनां त्रयाणां गुणानां तिरोभावः नाम अपचयः यत्र भवति, न्यूनता यत्र भवति तत्र स्त्रीत्वं। स्थितिः नाम एतेषां त्रयाणां स्थितिः इत्युक्ते अन्तरालावस्था नाम साम्यं यत्र भवति नपुंसकत्वं। तदेव भर्तृहरिणा उक्तम् आविर्भावः तिरोभावः स्थितिश्चेत्यनपायिनः इति। आविर्भावः इत्युक्ते पुंसि, तिरोभावः स्त्रियां, स्थितिः नपुंसके। धर्मामूर्तिषु सर्वासु लिङ्गत्वेनानुदर्शिताः। इदं शास्त्रीयं लक्षणं सर्वत्रापि वर्तते इति लिङ्गव्यवस्था कृता। एवं स्थिते अत्र भूषणसारकारः कौण्डभट्टः वदति सत्त्वरजस्तमो गुणानां साम्यावस्था नपुंसकत्वम् आधिक्यं पुंस्त्वम् अपचयः स्त्रीत्वं तत्तच्छब्दनिष्ठं तत्तद्वाच्यञ्च तमेव विरुद्धधर्ममादाय तटाशब्दाः भिद्यन्ते इति। अत्र प्रसङ्गात् किञ्चिदुच्यते
सत्वरजस्तमो गुणानां साम्यावस्था नपुंसकत्वम् आधिक्यं पुंस्त्वम् अपचयः स्त्रीत्वम् इत्यत्र नागेशादिभिः विरोधः नास्ति दीक्षितमहाशयस्य। किन्तु तत्तच्छब्दनिष्ठं तत्तद्वाच्यं च इत्यत्र उक्तं। शब्दनिष्ठत्वम् अङ्गीकृतं लिङ्गस्य, तत्तु नाङ्गीक्रियते नागेशादि, तत्तु अग्रे प्रदर्शयिष्यते। नाम कौण्डभट्टानाम् आशयः निरूप्यते। सम्प्रति कौण्डभट्टस्य मूलपङ्क्तयः उक्ताः भूषणसाररीत्या। तासां पङ्क्तीनाम् आशयः कः इत्युक्ते अत्र केचित् स्तनकेशवती इति लक्षणमेव शास्त्रीयव्यवहारप्रयोजकम्। खट्वादौ स्त्रीत्वाद्यारोपात् टाबादयः भवन्ति। लिङ्गानुशासनमपि अत्र प्रमाणम्। रात्राह्नः पुंसि इत्यादि सूत्राणि अत्र प्रमाणतया भवन्ति। एतदन्तौ द्वन्द्व तत्पुरुषौ पुंस्येव इति तदर्थः। अहोरात्रः पूर्वरात्रः द्व्यः इति। नाम स्तनकेशवती स्त्री स्यात् इति लौकिकं लक्षणं यद्वर्तते तदेव लौकिकं लक्षणं शास्त्रीयव्यवहारप्रयोजकम्। तर्हि खट्वादौ इदं नास्ति किल इत्युक्ते स्त्रीत्वाद् आरोपात् टाबादयः तत्र भवन्ति इति केषाञ्चित् मतं भवति इति। लिङ्गानुशासनं रात्राह्नः पुंसि इत्यादीनि सूत्राणि च अत्र मानं भवन्ति इत्यावृत्य एवं रीत्या केचन वदन्ति इति कौण्डभट्टस्य आशयः। भाष्यकाराणाम् आशयः कः इत्युक्ते भोः लौकिकलिङ्गाश्रयणे खट्वादौ टाबाद्यनिर्वाहः पूर्वमुक्तं। खट्वा इत्यादिषु टाबादयः न प्राप्नुवन्ति लौकिकलिङ्गस्य तत्र अभावात्। तच्चलिङ्गं केवलान्वयि अर्थनिष्ठञ्च। पुंलिङ्गः शब्दः इति तु उपचारात्। इदानीमत्र शङ्का भवति, भोः लिङ्गम् अर्थनिष्ठम् इत्युच्यते चेत् अकारान्तः पुंलिङ्गः रामशब्दः नाम शब्दनिष्ठत्वेन लिङ्गं तत्र प्रतिपाद्यते। भवद्भिः किमुच्यते? अर्थनिष्ठं लिङ्गम् इति। तर्हि अकारान्तः पुंलिङ्गः रामशब्दः, ईकारान्तः स्त्रीलिङ्गः गौरीशब्दः, अकारान्त नपुंसकलिङ्गः ज्ञानशब्दः इत्यादि व्यवहारः कथं तत्र भवति इति चेत् उपचारात् इति समाधानम्। कोऽर्थः? उपचारात् नाम लक्षणया इत्यर्थः। नाम वस्तुतः रमा गौरी इत्यादिषु यद्वर्तते तत्र नास्ति शङ्का। तर्हि अत्र लिङ्गस्य शब्दनिष्ठत्वं कथमित्युक्ते उपचारात् लक्षणया भवति। पुमान् लिङ्गम् अस्मात् प्रतीयते इति वा अर्थः। द्वितीयं समाधानम् उक्तम्। अथवा एवं वक्तुं शक्यते पुंलिङ्गः इति वर्तते। कोऽर्थः? पुमान् लिङ्गं यस्मात् प्रतीयते सः पुंलिङ्गः। एवं स्त्रीलिङ्गः इत्यत्रापि स्त्री लिङ्गं यस्मात् प्रतीयते सः स्त्रीलिङ्गः। एवं नपुंसकं लिङ्गं यस्मात् प्रतीयते सः नपुंसकलिङ्गः इत्येवं रीत्या तत्र व्युत्पत्तिः उच्यते। एतावता अर्थनिष्ठैव सः इति तत्र एतेषाम् आशयः। किञ्च तस्माच्छसो नः पुंसि आङो नास्त्रियां ह्रस्वो नपुंसके प्रातिपदिकस्य इति सूत्राणि सन्ति। शास्त्रीयव्यवहारे लौकिकव्यवहारे च एतान्येव निमित्तानि इति भाष्यकारणम् आशयः। कोऽर्थः इत्युक्ते रामान् इति अकारान्तः पुंलिङ्गः रामशब्दः तस्य द्वितीया बहुवचने रामान् नाम राम शस् लशक्वद् शकारस्य संज्ञा राम अस् प्रथमः पूर्वसवर्णः पूर्वसवर्णदीर्घे रामास् इति स्थिते तत्र अन्त्यस्य सकारस्य स्थाने तस्मात् चसो नः पुंसि इति सूत्रेण नकारादेशः विधीयते। इदानीं रामान् इत्यत्र वा भवतु वृक्षान् इत्यत्र वा भवतु नाम लौकिके वा शास्त्रीय वा इदमेव सूत्रं भवति। अनेनैव तत्र शसः सकारस्य नकारादेशः विधीयते।
एवम् आङ्गो नास्त्रियाम् इति सूत्रम्। घेः परस्याङ्गः न स्यात् अस्त्रियां। नाम तृतीया भक्ति एकवचनं भवति टा। आङ् इति टा संज्ञा प्राचाम् इति सिद्धान्तकौमुद्याम्। आङ् नाम टा इत्यस्य स्थाने तृतीय एकवचनस्य टा इत्यस्य न आदेशः भवति, स्त्रीलिङ्गे तु न भवति इत्युक्तम्। नाम यथा हरिणा इत्यादिकं तत्र उदाहरणत्वेन वक्तुं शक्यते। लौकिके एवं शास्त्रीये च लिङ्गे इदं समानम्। एवं ह्रस्वोनपुंसके प्रातिपदिकस्य इति सूत्रेण क्लीबे अजन्तस्य प्रातिपदिकस्य ह्रस्वः उक्तः। तत्र शास्त्रीयव्यवहारे लौकिकव्यवहारे च एतान्येव निमित्तानि इति भाष्यकाराः वदन्ति। अत्र जागृत्या लोकनीयम्। इतः पूर्वम् अत्र केचित् इत्यामरीत्या तेषाम् आशयः प्रदर्शितः, सम्प्रति भाष्यकाराणाम् आशयः प्रदर्शितः। वैशेषिकाः अत्र किं वदन्ति इत्युक्ते उपचयादेः विरुद्धधर्मस्य एकत्र समावेश अयोग एव। यथा तटः इति वर्तते, एकस्मिन्नेव तटे उपचयोपि अपचयोपि साम्योपि कथमिदं भवति? अतः तथा च कथं तटः तटी तटम् इत्यादयः व्यवहाराः सत्त्वादीनां क्षणिकत्वाभ्युपगमेपि युगपत्तया व्यवहार अनुपपत्तिः। भोः युगपत् तत्र उपचयः अपचयः साम्यमिति कथं भवति इति। अविकारिणि ब्रह्मणि तदसम्भवेन आत्मा ब्रह्म इत्यादि अनुभवत्यश्च। किञ्च ब्रह्म इत्युक्ते अविकारी, निर्विकल्पं निराकारम् इत्यादिरीत्या वेदान्तिनः वदन्ति। तत्र अविकारिणि ब्रह्मणि तदसम्भवेन नाम सत्त्वादीनां गुणानाम् उपचयः, सत्त्वादीनां गुणानाम् अपचयः, सत्त्वादीनां गुणानां साम्यम् इति लक्षणमुक्तं तत् लोके कदाचित् घटेत, किन्तु अविकारिणि ब्रह्मणि वा आत्मनि वा कथम् इदं सङ्गच्छते? भवतु आरोपः क्रियते इति पूर्वमुक्तम्। आरोपादिकञ्च पूर्वपक्षवादनं शोचमेव इति तत्तन्मत अभिनिवेश न शोभते। आरोपः कर्तुं शक्यते इत्युक्ते इदं समाधानं न घटते। अतः एते वैशेषिकाः किं वदन्ति इत्युक्ते पुंस्त्वादयः जातिविशेषाः। यथा गवि गोत्वं वर्तते, अश्वे अश्वत्वं वर्तते, घटे घटत्वं, तद्रीत्या पुरुषे पुंस्त्वं, स्त्रियां स्त्रीत्वं, नपुंसके नपुंसकत्वमिति पुंस्त्वादयः जातिविशेषाः भवन्ति इत्येव वक्तव्यम् इति वैशेषिकानां सिद्धान्तः। एतावत् तत्र किं जातम्? अत्र केचित् इत्यामरीत्या केषाञ्चित् आशयः प्रदर्शितः, भाष्यकाराणाम् आशयः प्रदर्शितः, वैशेषिकानां मतं किम् इत्यपि अत्र विचारितम्। सम्प्रति वैशेषिकानां मतं तदत्र उच्यते तिस्रो जातय एवैताः केषाञ्चित् समवस्थिताः अविरुद्धा विरुद्धाभिर्गोमहिष्यादि जातिभिः। नाम वैशेषिकाः एवं रीत्या वदन्ति इति वाक्यपदीये भर्तृहरिणा लिङ्गसमुद्देशे इयङ्कारिका प्रोक्ता। तिस्रो जातय एवैताः नाम स्त्रीत्वजातिः, पुंस्त्वजातिः, नपुंसकत्वजातिः, केषाञ्चित् समवस्थिताः, केषाञ्चित् इत्युक्ते वैशेषिकानां मते समवस्थिताः तिस्रः जातयः अविरुद्धा विरुद्धाभिः गोमहिष्यादिजातिभिः इति। केषाञ्चित् इत्युक्ते केषाञ्चित् मतानुसारेण तिस्रः अविरुद्धाः विरोधरहिताः जातयः भवन्ति। स्त्रीत्वयः विरुद्धाभिः परस्पर विरुद्धाभिः गोमहिष्यादिजातिभिः नाम गोत्वादिजातिभिः समवस्थिताः युक्ताः सन्ति। अत्र किञ्चित् आलोचनीयम्। अविरुद्धा विरुद्धाभिर्गोमहिष्यादिजातिभिः इति। सम्प्रति प्रश्नः गौः इति शब्दः श्रूयते। गोत्वं कुत्र वर्तते इत्युक्ते गवि एव वर्तते, न तु अश्वादौ। एवम् अश्वः इति शब्दः, अश्वत्वजातिः कुत्र वर्तते इत्युक्ते अश्वे एव वर्तते, न तु गवादौ। एवं गजः इत्युक्तेपि गजत्वजातिः गज एव भवति, न तु अन्यत्र इति। सम्प्रति किमुक्तं भवद्भिः? स्त्रीत्वजातिः एवं पुंस्त्वजातिः नपुंसकत्वजातिः इत्युक्ते
यथा वृक्ष इति वर्तते, वृक्षे वृक्षत्वजातिर्व वर्तते पुंस्त्वजातिरपि। एवं खट्वा इति वर्तते, खट्वायां खट्वात्वजातिः वर्तते, एवं स्त्रीत्वजातिर्वर्तते। कथमिदं? यतोहि पूर्वमुक्तं गविगोत्वरूपजातिरेव वर्तते, न तु अश्वत्वादिजातिः। तद्रीत्या इदं विरुद्धं किल इत्युक्ते अविरुद्धा विरुद्धाभिर्गोमहिष्यादिजातिभिः, नाम विरुद्धाभिः गोत्व महिषत्वजातिभिः अविरुद्धत्वेन एते भवन्ति पुंस्त्वादयः इति वैशेषिकानाम् आशयः भवति इति भर्तृहरिणा उक्तम्। अत्र तत्त्वदर्शिनः अस्मद्गुरुचरणाः महामहोपाध्यायाः व्याकरणवगेशाश्च एवम् अभिप्रयन्ति। प्रथममते अत्र केचित् इत्युक्ते तत्र लौकिकलिङ्गे पृथक् शक्तिकल्पना न इति लाघवमस्ति। ಇದು ಖಟ್ವಾದ್ಯರ್ಥಂ ಸ್ತ್ರೀತ್ವಾದ್ ಆರೋಪಃ ತತ್ರ ಅಭ್ಯುಪೇಯಃ. ಚರಮಮತೆ ನಾವು ವೈಶೇಷಿಕಾಣ ಮತೆ ಜಾತಿ ಕಲ್ಪನಾಯಾಂ ಗೌರವ ನಮ ಸ್ತ್ರೀತ್ವಮಿತಿ ಕಾಚನ ಜಾತಿಃ ಪುಂಸ್ತ್ವಿತಿ ಕಾಚನ ಜಾತಿಃ ನಪುಂಸಕ ಜಾತಿ ತತ್ರ ಗೌರವಂ ಅನಾರೋಪಶ್ಚ. ಭಾಷ್ಯಮತೆ ತು ಉಭಯಂ ಕಲ್ಪ್ಯಂ ಅತಃ ಭಾಷ್ಯಮತಂ ಸುಷ್ಠು ಕಿಂತು ಗೌರವಗ್ರಸ್ತಂ. ಅತಃ ಲಿಂಗಸ್ಯ ಶಬ್ದನಿಷ್ಠತ್ವಾತ್ ನ ಆರೋಪಾದಿಕಂ ಆಶ್ರಯತೆ, ಪಾರಿಭಾಷಿಕಂ ಲಿಂಗಮೇವ ಸರ್ವತ್ರ ವ್ಯವಸ್ಥಾಪಕಂ ಇತಿ ನಮ್ಮ ವೈಯಾಕರಣಭೂಷಣಸಾರಸ್ಯ ತತ್ವದರ್ಶಿನಿ ಇತಿ ನಾಮ್ನಾ ಗುರುಚರಣೈಃ ಕಾಚನ ವ್ಯಾಖ್ಯಾ ಪ್ರಣೀತ. ತಸ್ಯಾಂ ವ್ಯಾಖ್ಯಾಯಾಂ ಏತೆ ಅಂಶಾಃ ಸಂತಿ. ಪುಂಲಿಂಗಶಬ್ದಃ ಇತಿ ವ್ಯವಹಾರಃ ಕಥಂ ಭವತಿ इति चेत् इदम् अयं व्यवहारः भवति, अनेन व्यवहारेण लिङ्गं शब्दनिष्ठमेव भवति. यथा ह्रस्वत्वदीर्घत्वादिवत् नाम एकस्मिन्नेव अकारे ह्रस्वत्वरूपजातिः वर्तते, दीर्घत्वरूपजातिः प्लुतत्वरूपजातिः वर्तते. एकस्मिन्नेव इकारे ह्रस्वत्वं दीर्घत्वं प्लुतत्वं च यथा वर्तते तद्वत् स्त्रीत्वादि विरुद्धधर्मम् आदाय शब्दाः भिद्यन्ते. एवं स्थिते लिङ्गस्य अर्थनिष्ठत्वे तु एतद्व्यवहार अनुपपत्तिरेव. नाम लिङ्गं शब्दनिष्ठम् इत्येव कौण्डभट्टस्य सिद्धान्तः. लिङ्गं यदि अर्थनिष्ठम् इत्युच्यते चेत् पूर्वोक्ताः व्यवहारः न सिद्ध्येयुः. किञ्च लिङ्गस्य शब्दनिष्ठत्वादेव सर्वत्रापि पदार्थे अयं पदार्थः, इयं व्यक्तिः, इदं वस्तु इति व्यवहारः सूपपादः भवति इति कौण्डभट्टाशयः. एतावता वैयाकरणभूषणसाररीत्या गुरुचरणैः इदं व्याख्यानं कृतं. तावता गुरुचरणानाम् अयं सिद्धान्तः इति नास्ति. यतोहि गुरुचरणास्तु नागेशसिद्धान्तानुयायिनः इति प्रसिद्धमिदम्. अत्र नागेशोपाध्यायाः एकार्थे शब्दान्यत्वा दृष्टं लिङ्गान्यत्वमिति भाष्योक्ते अर्थनिष्ठं केवलान्वयी. पश्यन्तु कियान् भेदः. एतावता कौण्डभट्टमतानुसारेण लिङ्गं शब्दनिष्ठमेव इति निरूपितं, किन्तु नागेशोपाध्यायाः इदं मतं नाङ्गीकुर्वन्ति. कौण्डभट्टमतनिराकरणा इयं पङ्क्तिः प्रवृत्ता. अतः लिङ्गं सर्वदा अर्थनिष्ठमेव. अत एव भाष्ये संस्थानप्रसवो लिङ्गमास्थेयौ अर्थम् आश्रित्य तत्र लिङ्गं भवति इति लिङ्गलक्षणम् उक्तम्. तदुपरि शङ्का, भोः संस्थानप्रसवौ लिङ्गम् आस्थेयौ इत्युक्तं सत्यं, कस्य पुनः संस्थानं स्त्री प्रवृत्तिर्वा पुमान् भवति? कस्य संस्थानं स्त्री, कस्य प्रवृत्तिः पुमान् इति चेत् समाधानं गुणानां. नाम गुणानां संस्थानं, गुणानां प्रवृत्तिः, गुणानां संस्थानं स्त्री, गुणानां प्रवृत्तिः पुमान्. तदेव गुणानां पुनः केषाम् इत्युक्ते शब्दस्पर्शरूपरसगन्धानां सर्वाणि द्रव्याणि संस्थानप्रसवगुणाः. सर्वाण्यपि द्रव्याणि नाम चेतनानि वा अचेतनानि वा खट्वादीनि सर्वत्रापि संस्थानप्रसवगुणाः एव भवन्ति सर्वाणि द्रव्याणि.
లింగం శబ్దనిష్టం ఇత్యుచ్యతే చేత్ రూపాదీనాం శబ్దగతతత్వం నాస్తి ఇతి హేతోః తదసంగతిః. పూర్వమిద ఉక్తం తర్हि పుంలింగశబ్ద ఇది వ్యవహారः కథమితి చేత్ వాచ్యవాచకయోः అభేదాత్. నామ అకారాంతః పుంలింగः రామశబ్దः అనేన శబ్దేన కः అభిధీయते ఇత్యుక్తే శ్రీరామచంద్ర అభిధీయతే. శబ్దः కः ఇత్యుక్తే రామ రేఫోత్తరవర్తి ఆకారోత్తరవర్తి మకారోత్తరవర్తి అత్వరూప ఆనుపూర్ విశేష విశిష్టः యः శబ్దः సः. అనయోర్ద్వయోः అభేదకల్పనాయ లక్షణయ పుంలింగశబ్దः ఇత్యుచ్యతే. అథవా అర్ష ఆదిభ్యో చితి తద్ధి ప్రకరణే మత్వర్థకः ప్రత్యయः నామ పుంలింగం అస్య అస్తి ఇది పుంలింగః ఇత్యేవరీత్యా అర్థపరత్వేన సమాశ్రీయతే. అతః లింగం సర్వదా అర్థనిష్టమేవ భవతి. అత్ర జాగృతే శ్రూయతాం లింగం అర్థనిష్టం ఇత్యత్ర కిం ప్రమాణం నాగేశోపాధ్యాయస్య ఇత్యుక్తే సంస్థానప్రసో లింగం ఆస్థేయౌ సుకృతాంతదః ఇతి భాష్యకారాణం వచనం ప్రమాణం. కించ వాచ్యవాచకయోరభేదాత్ లక్షణా స్వీకరితే అర్షాదిత్వేన వా అర్థపరహేవ భవతి. అతః సర్వదాపి లింగం అర్థనిష్టమేవ ఇది నాగేశోపాధ్యాయ. ఏవం స్థితే లింగం అర్థనిష్టం కేవలాన్వయీ ఇత్యుక్తం. అత్ర ప్రసంగాత్ అవశ్యం వక్తవ్యమితి ధియా కేవలాన్వయినః లక్షణం కించిదుచ్యతే. అనుమానం త్రివిధం భవతి. కథం? అన్వయ వ్యతిరేకి, కేవలాన్వయి, కేవల వ్యతిరేకి ఇది భేదాత్. అన్వయ మాత్ర వ్యాప్తికం లింగం కేవలాన్వయి. కేవలం అన్వయ వ్యాప్తి యస్యా తత్ కేవలాన్వయి. నామ యస్య లింగస్య అన్వయ వ్యాప్తిరేవ భవతి న కదాచిద్ వ్యతిరేక వ్యాప్తి తత్ కేవలాన్వయి. యథా ఘటోభిధేయః ప్రమేయత్వాత్ ఇతి. అత్ర ఘటః పక్షః అభిధేయత్వం సాధ్యం ప్రమేయత్వం హేతుః. అభిధేయత్వం నామ కిం? వాచ్యత్వం. ప్రమేయత్వం నామ ప్రమా విషయత్వం. అత్ర యః యః ప్రమేయత్వవాన్ భవతి స సర్వోపి అవిధేయత్వవాన్ యథా పటః. వ్యతిరేక వ్యాప్తి శూన్యత్వే సతి అన్వయ వ్యాప్తిమత్వం కేవలాన్వయిత్వం ఇది వక్తుం శక్యతే. నామ అన్వయ మాత్ర వ్యాప్తికం లింగం కేవలాన్వయి ఇత్యస్య కోర్థ ఇత్యుక్తే వ్యతిరేక వ్యాప్తి శూన్యత్వే సతి అన్వయ వ్యాప్తి మత్వం కేవలాన్వయిత్వం. నామ యథా ఘటోభిధేయః ప్రమేయత్వాత్ ఇతి. నామ ఏ ఏ పదార్థాः భవంతి తే సర్వేపి తత్ర అభిధేయత్వేన వ్యవహ్రియంతే. అనయైవ రీత్యా ప్రకృతే లింగం కేవలాన్వయి అర్థనిష్టం భవతి ఇది నాగేశోపాధ్యాయానం సిద్ధాంతః. అనంతరం అత్ర శేఖరకారాः వదంతి ఏతావత కిం జాతం లింగం శబ్దనిష్టం ఇది కౌండభట్టాదీనాం ఆశయః తథా న లింగం అర్థనిష్టమేవ ఇది ఏతైః ఉక్తం. శేఖరకారాः వదంతి ఇయం వ్యక్తి ఇదం వస్తు అయం పదార్థః ఇది త్రివిధ వ్యవహారస్య పదార్థ మాత్రే సత్వాత్ లింగం అర్థనిష్టం ఇత్యన్వయః. కేనచిత్ శబ్దేన కించిద్ వస్తు ఏకైక విశిష్టమేవ, కేనచిత్ పర్యాయేణ లింగద్వయ విశిష్టం, కేనచిత్ లింగత్రయ విశిష్టం ఇది లింగానుశాసనాదితో నిర్ణీయం. ఏం స్థితే కేచన శబ్దాः ద్విలింగాः భవంతి, కేచన त्रिलिंगाः भवन्ति, अपरे केचन तु केवलम् एकलिंगकाः भवन्ति. केनचित् शब्देन किञ्चित् वस्तु एकैकलिंगविशिष्टमेव, केनचित् शब्देन पर्यायेण लिंगद्वयविशिष्टं, केनचित् लिंगत्रयविशिष्टम् इति कथं ज्ञायते? लिंगानुशासनादितः इत्युक्तं. लिंगानुशासनं भगवता पाणिनिना एव तत्र पुमान् स्त्री नपुंसकम् इत्येवम् आरभ्य प्रति प्रकरणमपि नाम पुं प्रकरणं स्त्री प्रकरणं एव नपुंसक प्रकरणं. तत्र के यथा घयजबाः पुंसि घै प्रत्ययान्तः अच् प्रत्ययान्तः अप् प्रत्ययान्तस्य पुंलिङ्गे भवन्ति इति भावे लिडन्तः. एवं रीत्या शब्दानां लिङ्गव्यवस्था लिङ्गानुशासनेन कृता. एवम्
आदितः इत्युक्तम्। आदिः इत्युक्ते अत्र अर्थद्वयं वक्तुं शक्यते, कोशादिप्रामाण्येनापि। यथा अमरा निर्जरा देवाः इत्युक्ते अमरादयः शब्दाः पुंस्येव भवन्ति। तटस्त्रिषु इत्यनेन तटादयः शब्दाः त्रिषु भवन्ति। एवं केचन लिङ्गद्वये भवन्ति इति आदिशब्देन कोशस्य ग्रहणम्। एवम् आदिशब्देन तत्र शिष्टानां व्यवहारोऽपि प्रमाणम् इति तेन तत्र निर्णयः कर्तुं शक्यते। अत्र गुणानाम् उपचयादिना व्यवस्था कृता, पदार्थमात्र इदं भवति इति लिङ्गम् अर्थनिष्ठं केवलान्, अत एव इयं व्यक्तिः इत्यादि व्यवहारः। अत्र प्रश्नः भवति, लिङ्गस्य केवलान्वयित्वे दारशब्देन स्त्रीत्वस्य प्रतीतिः, अपशब्देन पुंस्त्वस्य प्रतीतिः, ज्ञानशब्देन स्त्रीत्वस्य प्रतीतिः स्यात्। यतोहि केवलान्वयी इत्युक्तं। केवलान्वयी इत्युक्ते पूर्वमुक्तं व्यतिरेकव्याप्तिशून्यत्वे सति केवलम् अन्वयः एव यत्र वर्तते तत्र। तर्हि दारशब्दः यः वर्तते, वस्तुतः अयं पुंलिङ्गशब्दः, अकारान्तः पुंलिङ्गः दारशब्दः नित्यं बहुवचनं, किन्तु तत्र स्त्रीत्वस्य प्रतीतिः कुतः नास्ति। एवम् अपशब्दः वर्तते, तत्र पकारान्तः स्त्रीलिङ्गः अपशब्दः, अयं बहुवचनान्ते। आपः अपः अद्भिः अद्भ्यः अद्भ्यः अपाम् अप्सु, तत्र पुंस्त्वं कुतो नास्ति। एवम् अकारान्त नपुंसकलिङ्गः ज्ञानशब्दः, अत्र स्त्रीत्वस्य प्रतीतिः कुतो नास्ति इति। कदा अयं दोषः लिङ्गं केवलान्वयी इति चेत् समाधानं भवति, लिङ्गस्य पदार्थमात्रे सत्त्वेपि तद्विवक्षा एव व्यवहारनियामकः, विवक्षामाश्रित्य भवति। अत एव केनचित् शब्देन किञ्चित् वस्तु एक द्वि त्रीलिङ्गविशिष्टमिति निर्णीयते, नाम विवक्षाम् आश्रित्य, अतः विवक्षा एव व्यवहारनियामको भवति। यथा स्त्री इत्यधिकारे तलन्तः इति सूत्रं, कुत्र लिङ्गारशासने, भगवता पाणिनिना प्रणीते लिङ्गारशासने स्त्री इत्यधिकारसूत्रं। तत्र तलन्तः इत्युक्ते नाम तलन्तः स्त्रियां भवति इत्यर्थः। यथा शुक्लता, ग्रामता, पटुता इत्यादिषु। एवं पुमान् इत्यधिकारः, तत्र घयबन्धः पुंसि भवति इति। पाकः इति शब्दः वर्तते, पचधातोः घञ् प्रत्यये पाकः, घयन्तः सर्वदापि पुंसि एव भवति। एवम् अप् प्रत्ययान्तः पुंसि एव भवति, रुदोरप्। एवं नपुंसकम् इति सूत्रं, तत्र भावे ल्युडन्तः इति, नाम भावार्थे यः लिट् प्रत्ययान्तो भवति सः हसनम् इत्यादिषु नपुंसके भवति। अनया रीत्या विवक्षा व्यवहारनियामकः भवति, नाम शास्त्रकाराणां विवक्षा यथा भवति तद्रीत्या लिङ्गव्यवस्था तत्र भवति। अत्र भर्तृहरिः एवं वदति, नागेशोपाध्यायः शेखरपङ्क्तौ लिङ्गानुशासनादितः इत्येवं रीत्या तेन पदं प्रयुक्तं नागेशोपाध्यायः। तत्र पूर्वमुक्तं लिङ्गानुशासनादितः, आदिशब्देन मया उक्तं कोशादीनां ग्रहणमिति। एवं शिष्टव्यवहारोऽपि अतीते पाठे इदमागतं। भर्तृहरिः भावतत्त्वविदिशिष्टाः शब्दार्थेषु व्यवस्थितं यद्धर्म्येऽङ्गतामेति लिङ्गं तत्तत् प्रचक्षते। भावतत्त्वदृशः नाम पदार्थानां तत्त्वं ये जानन्ति ते शिष्टाः, शब्दार्थेषु व्यवस्थितं लिङ्गं नाम एवं रीत्या प्रयुज्यते चेदेव, न एकै न तत्तच्छब्दस्य अस्मिन् लिङ्गे प्रयोगः इति उच्यते चेदेव धर्मे अङ्गतामेति एकशब्दः सम्यक् ज्ञातः इत्यत्र, नाम परम्परा नाम शिष्टानां व्यवहारम् आश्रित्य तत्तच्छब्दस्य तत्तल्लिङ्गे प्रयोगः क्रियते चेदेव एकशब्दः सम्यक् ज्ञातः इति वचनं तत्र परिपालितं भवति, तदानीं धर्मः उत्पद्यते। शेखरकाराः तत्र स्तनकेशवती स्त्रीशा लोमशः पुरुषस्मृतः इत्यादि लौकिकलिङ्ग असम्भवे शास्त्रीयं कार्यं शास्त्रीये उक्ते एव तत्सम्भवेतु शास्त्रीविशिष्टे लौकिके इति। स्तनकेशवती स्त्रीशात् लोमशः पुरुषस्मृतः इत्यत्र क्रमेण मतुप्रत्ययः शप्रत्ययः इति पूर्वमुक्तम्। इदानीं पशुना यजेत इति वर्तते। लौकिकलिङ्गसम्भवेतु अत्र पशुः इत्युक्ते पुंपशुः,
शास्त्रीयविशिष्टे लौकिके शास्त्रीयं कार्यम् आङ्मनास्त्र्यं नाम अत्र लौकिकः पशुः नाम पूर्वमुक्तञ्च लोवशः पुरुषः स्मृतः इति तत् अत्र आयाति अत एव आङ्गोनास्त्र्यं सूत्रेण उक्तः नादेषु तत्र प्रवर्तते भाष्यकारे उक्तं एषु च पुंसादिशब्दानां वृद्ध्यादिवत् शास्त्रीयः संकेतः अवश्यं सुकृतान्ते आस्थेयः वृद्धिरादेश आकार ऐकार औकारण वृद्धि इति संज्ञा अदें गुणः अकार एकार ओकारणं गुणः इति संज्ञा क्तक्तवतु निष्ठा क्ता क्तवतु अनयोतो हि निष्ठा इति संज्ञा यथा तत्र उक्ता तद्रीत्या पुंसादिशब्दानामपि शास्त्रीयः संकेत अवश्यं सुकृतान्ते आस्थेयः इति स्त्री इत्यादीनां संज्ञात्वेन लघ्वी संज्ञा युक्ता टिगुभादिवत् इदानीम् उच्यते नाम पुमान् इति संज्ञा स्त्री इति संज्ञा नपुंसक इति संज्ञा अत्र उच्यते संज्ञा च नाम यतो न लघीयः इति यथा अचोन्त्यादिटि दादा घ्वदा यचिभम् इत्यावरीत्या टि संज्ञा घु संज्ञा भ संज्ञा इत्यावरीत्या संज्ञा च नाम यतो न लघीयः इति सिद्धान्तः सर्वत्रापि लघ्वी संज्ञा एव कर्तव्या यत्र क्वापि महती संज्ञा क्रियते चेत् तत्र अवश्यं कश्चन अर्थविशेषो भवति तद्रीत्या प्रकृतेऽपि महासंज्ञाकरणात् स्त्री इति महासंज्ञा एवं पुमान् इति महासंज्ञा नपुंसक महासंज्ञा तेन किं महासंज्ञाकरणात् लौकिकोऽप्यर्थः अवगम्यते यथा किञ्चित् विचारयामः बहुगणवतुडति संख्या इति सूत्रम् अत्र बहुगणवतुडति चतुर्णां संख्या संज्ञा शास्त्रकारैः उक्ता किन्तु संख्या इति महासंज्ञाकरणेन एकद्व्यादीनां लौकिकानपि संख्या संज्ञा सिद्ध्यति इति तद्वत् प्रकृतेऽपि महासंज्ञायाः करणेन नाम लघ्व्यां संज्ञायां कर्तव्य महासंज्ञाकरणेन लौकिकोऽपि अर्थः अत्र स्वीक्रियते अतः नत्वादिशास्त्रप्रवृत्तौ तस्माच्च सो नपुंसी आङ्गोनास्त्र्यम् इत्यादि शास्त्रप्रवृत्तौ लौकिकोऽपि लिङ्गं निमित्तत्वेन आश्रीयते इति शेखरकारः वदन्ति शास्त्रीयमपि शब्दतो बुध्यते तथा अनुभवात् उपचय अपचययोः स्थितेरपि सत्त्वेन तन्मात्रविवक्षायां सामान्ये नपुंसकम् इति प्रवादः इति अत्र प्रश्नः शास्त्रीयलिङ्गं शब्दनिष्ठं चेत् घटान् इत्यादौ नकारादिनं तस्माच्च स्वनुपनादेशः कथं युज्यते अर्थनिष्ठं चेत् पुंस्त्वे वाच्य इत्यर्थो वक्तव्यः नाम तदानीं लिङ्गं शब्दनिष्ठम् इति चेतेव घटान् इत्यादौ नादेश युज्यते अर्थनिष्ठं चेत् पुंस्त्वे वाच्ये इत्यर्थो वक्तव्यः घटादीनां पुंस्त्वञ्च शक्तिं विना न संभवति सा च शक्तिः लोकव्यवहारादेव लोकव्यवहारे शास्त्रीयलिङ्ग असम्भवः एवञ्च अनुभव अतिरिक्तं प्रमाणं नास्ति तथा च घटानित्यादौ नादेशाद्यनापत्तिः इति प्रश्नः कृतः समाधानम् उच्यते शास्त्रीयं लौकिकञ्च लिङ्गं शब्दे बोधविषयः लिङ्गमपि प्रातिपदिकार्थः घटादिप्रातिपदिकानां लौकिकं लिङ्गं न सम्भवति अतः शास्त्रीयमेव तदर्थः इति तस्य बोधे भानाभावे मानाभावः अतः शास्त्रीयमेव तदर्थः इति तदस्य बोधे भानाभावे मानाभावः अतएव उदीचामादस्थानेकपूर्वायाः इति सूत्रे यकपूर्वायाः इति स्त्रीलिङ्गनिर्देशः कृतः तेन विशेषणसामानाधिकरण्येन आतः इत्यस्य स्त्रीप्रत्यय आकारबोधकत्वं सङ्गच्छते एवञ्च शास्त्रीयलिङ्गस्य शाब्दबोधविषयत्वं रुष्यनुभवसिद्धम् एवं स्थिते सामान्येन पुंसकम् इति व्यवहारः वर्तते यथा मृदुपचति इति इदानीं तत् प्रतीतिः कथं सा प्रतीतिः इत्युक्ते गुणानाम् आविर्भावः पुमान् तिरोभावः स्त्री साम्यं नपुंसकं यद्वा
तेषां गुणानाम् उपचये पुंस्त्वं तेषां गुणानाम् अपचये स्त्रीत्वं सत्त्वादीनां गुणसाम्येन पुंसकत्वम् इति। अत्र दृढं भक्तिः यस्य सः दृढभक्तिः। अत्र प्रश्नः आयाति, दृढा भक्तिः यस्य सः इति विग्रहः वक्तव्यो वा दृढं भक्तिः इति वक्तव्यो वा चेत् उभयं साधु। कथम्? अदार्ढ्यनिवृत्तिमात्रपरत्वेन अत्र दृढशब्दप्रयोगः, अतः लिङ्गविवक्षा नास्ति। अदार्ढ्यं नास्ति किन्तु दृढता एव वर्तते, तावदेव। अदार्ढ्यनिवृत्तिमात्रपरत्वेन अत्र दृढशब्दप्रयोगः भवति, लिङ्गविवक्षा अत्र नास्ति। यदि लिङ्गविशेषविवक्षा क्रियते चेत् दृढा भक्तिः यस्य सः दृढभक्तिः इत्येवं रीत्या पूर्वमुक्तं। सामान्यनपुंसकगदागतम् इत्युक्ते साम्ये, यदा तु लिङ्गविशेषविवक्षा क्रियते चेत् सत्त्वादीनां गुणानाम् उच्चयादिकं वीक्ष्य चेत् दृढा भक्तिः यस्य इत्येवं रीत्या उभयोस्माकं सम्मतमेव इति तत्त्वबोधिन्याम् इदं स्पष्टतया वर्तते। अनया रीत्या सत्त्वादीनाम् उपचयादिना पुंस्त्वं स्त्रीत्वं नपुंसकत्वम् इति भवति इति, पुंस्त्वादीनां जातिविशेषत्वे हरिवचनप्रामाण्यं, लिङ्गं शब्दनिष्ठमेव इति कौण्डभट्ट आशयः, जातिविशेषः इति वैशेषिकाः वदन्ति, जातिविशेषत्वे हरिवचनप्रामाण्यं तत्त्वदर्शिनी रीत्या कौण्डभट्ट आविष्कारः, लिङ्गम् अर्थनिष्ठमेव इति भाष्यरीत्या विचारः, लिङ्गानुशासनादना लिङ्गनिर्णयः भवति इति निरूपणं, लौकिकलिङ्ग असम्भवे शास्त्रीयं शास्त्रीये उक्ते एव इति, सामान्यनपुंसक इति प्रवादस्य मूलम् इत्येते अंशाः अस्मिन् पाठे विचारिताः इति शम्।